ఓం శ్రీ దత్తగురవాయ నమః. శ్రీ దత్తాత్రేయ స్తోత్ర నిధిలోనిది ఈ అద్భుతమైన వజ్రకవచ స్తోత్రం. కథం సంకల్పసిద్ధి స్యాద్వేదవ్యాసకలౌ యుగే ధర్మార్థకామమోక్షాణాం సాధనం కిముదాహృతం. వ్యాసోవాచ శృణ్వంతు ఋషయः సర్వే శీఘ్రం సంకల్పసాధనం సగృదుచ్చారమాత్రేణ భోగమోక్షప్రదాయకం. గౌరీశృంగే హిమవతः కల్పవృక్షోపశోభితం దీప్తే దివ్యమహారత్న హేమమండపమధ్యగం రత్నసింహాసనాసీనం ప్రసన్నం పరమేశ్వరం మందస్మితముఖాంబోజం శంకరం ప్రాహ పార్వతీ. శ్రీదేవ్యోవాచ దేవదేవ మహాదేవ లోకశంకర శంకర మంత్రజాలాని సర్వాణి యంత్రజాలాని కృత్స్నశః తంత్రజాలాన్యనేకాని మాయా త్వత్తః శ్రుతాని వై ఇదానీం దృష్టమిచ్ఛామి విశేషేణ మహీతలం ఇత్యుదీరతమాకర్ణ్య పార్వత్యా పరమేశ్వర కరేణ మృజ్య సంతోషాత్ పార్వతీం ప్రత్యభాషత. మయేదానీం త్వయా సార్ధం వృషమారుహ్య గమ్యతే ఇత్యుక్త్వా వృషమారుహ్య పార్వత్యా సహ శంకర యయౌ భూమండలం ద్రష్టుం గౌర్యాశ్చిత్రాని దర్శయన్ క్వచిద్వింధ్యాచలప్రాంతే మహారణ్యే సుదుర్గమే తత్ర వ్యాహర్తుమాయాంతం బిల్లాం పరుషుధారిణం వధ్యమానం మహావ్యాఘ్రం నఖదంష్ట్రాభిరావృతం అతీవ చిత్రచారిత్ర్యం వజ్రకాయ సమాయుతం అప్రయత్నమనాయా సమాఖిన్నం సుఖమాస్థితం పలాయంతం మృగం పశ్యద్వ్యాఘ్రో భీత్య పలాయితః ఏకదాశ్చర్యమాలోక్య పార్వతీ ప్రాహ శంకరం. శ్రీపార్వత్యువాచ కిమాశ్చర్యమగ్రే శంభో నిరీక్ష్యతాం ఇత్యుక్తః సతతః సంబుర్దృష్ట్వా ప్రాహ పురాణవేద్. శ్రీశంకర ఉవాచ గౌరీ వక్ష్వామి తే చిత్రమావాగ్ననాసగోచరం అదృష్టపూర్వమస్మాభిర్నాస్తి కించిన్న కుత్రచిత్ మయా సమ్యక్ సమాసేన వక్ష్యతే శృణు పార్వతీ. అయం దురాశ్రవ నామ బిల్లః పరమధార్మికः సమిత్కుశ ప్రసూనాని కందమూలఫలాదికం ప్రత్యహం విపినం గత్వా సమాదాయ ప్రయాసత ప్రియే పూర్వం మునీంద్రేభ్యः ప్రయచ్చతి నవాంఛితి తేపి తస్మిన్నపి దయాం కుర్వతే సర్వమౌనినః. దలాదనో మహాయోగి వసన్నేవ నిజాశ్రమే కదాచిదస్మరత్ సిద్ధం దత్తాత్రేయం దిగంబరం. దత్తాత్రేయః స్మర్తృగామి చేతిహాసం పరీక్షితుం తత్క్షణాత్ సోపి యోగీంద్రో దత్తాత్రేయసముత్థితః. తం దృష్ట్వాశ్చర్యతోషాభ్యాం దలాదనమహాముని సంపూజ్యాగ్రే నిషీదంతం దత్తాత్రేయమువాచ తం. మయోపహుతః సంప్రాప్తో దత్తాత్రేయమహామునే స్మర్తృగామి త్వమిత్యేతత్ కిం వదంతిం పరీక్షితిం. మయాధ్య సంస్మృతోషి త్వమపరాధం క్షమస్వ మే. దత్తాత్రేయోవాచ
दत्तात्रेयो मुनिं प्राह मम प्रकृतिरीदृशी अभक्त्या वा सुभक्त्या वा यः स्मरेन्नामनन्यधी तदानीं तमुपाज्ञमा ददामि तदभीप्सितं दत्तात्रेयो मुनिं प्राह दलादनमुनीश्वरं यदिष्टं तदतृणीष्वतं यत्प्राप्तोऽहं त्वया स्मृतः दत्तात्रेयं मुनिं प्राह मया किमपि नोच्यते त्वच्चित्ते यत् स्थितं तन्मे प्रयच्छ मुनिपुङ्गव श्रीदत्तात्रेयोवाच ममास्ति वज्रकवचं गृहाणीत्यवदन्मुनिं तथेत्यङ्गीकृतवते दलादमुनये मुनिः स्ववज्रकवचं प्राह ऋषिश्चन्द्रपुरःसरं न्यासं ध्यानं फलं तत्र प्रयोजनमशेषतः अस्य श्रीदत्तात्रेयवज्रकवचस्तोत्रमन्त्रस्य किरातरूपी महारुद्रऋषिः अनुष्टुप्चन्द्रः श्रीदत्तात्रेयो देवतान्द्रां बीजम् आं शक्तिः क्रौं कीलकम् ॐ आत्मने नमः ॐ द्रीं मनसे नमः ॐ आं द्रीं श्रीं सौं ॐ क्लां क्लीं क्लूं क्लैं क्लौं क्लं श्रीदत्तात्रेयप्रसादसिद्ध्यर्थजपे विनियोगः करन्यासः ॐ द्रां अङ्गुष्ठाभ्यां नमः ॐ द्रीं तर्जनीभ्यां नमः ॐ द्रूं मध्यमाभ्यां नमः ॐ द्रैं अनामिकाभ्यां नमः ॐ द्रौं कनिष्ठिकाभ्यां नमः ॐ द्रः करतलकरपृष्ठाभ्यां नमः हृदयादिन्यासः ॐ द्रां हृदयाय नमः ॐ द्रीं शिरसे स्वाहा ॐ द्रूं शिखायै वसट् ॐ द्रैं कवचाय हुं ॐ द्रौं नेत्रत्रयाय वौषट् ॐ द्रः अस्त्राय फट् ॐ भूर्भुवः सुवरोमिति दिग्बन्धः ध्यानं जगदङ्कुरगन्धाय सच्चिदानन्दमूर्तये दत्तात्रेयाय योगीन्द्रचन्द्राय परमात्मने कदा योगी कदा भोगी कदा नग्नः पिशाचवत् दत्तात्रेयो हरिसाक्षात् भुक्तिमुक्तिप्रदायका वाराणसीपुरस्नायी कोल्हापुरजपादरा माहुरीपुरभीक्षासी सह्यसायी दिगम्बरा इन्द्रनीलसमाकारश्चन्द्रक्रान्तिसमद्युती वैडूर्यसदृशस्फूर्तिश्चलत्किञ्चिज्जटाधरा स्निग्धधावल्ययुक्ताक्षोऽत्यन्तनीलकनीनिका भ्रूवक्षश्मश्रुनीलाङ्कः शशाङ्कसदृशानना हासनिर्जितनीहारा कण्ठनिर्जितकम्बुका मांसलांशो दीर्घबाहुपानिर्जितपल्लवा विशालपीनवक्षाश्च ताम्रपानिर्दलोदरा पृथुलश्रोणिललितो विशालजगनस्थला रम्भास्तम्भोपमानोरुरज्जानुपूर्वैकजङ्घका गूढगुल्पकूर्मपृष्ठो लसत्पादोपरिस्थला रक्तारविन्दसदृशरमणीयपदाधरा चर्माम्बरधरो योगी स्मृत्युगामि क्षणे क्षणे ज्ञानोपदेशनिरतो विपद्धरणदीक्षिता सिद्धासनसमासीना ऋजुकायो हसन्मुखा
वामहस्तेन वरदो दक्षिणेन भयङ्करा बालोन्मत्तपिशाचिभिः क्वचिद्युक्तपरीक्षिता त्यागी भोगी महायोगी नित्यानन्दो निरञ्जनः सर्वरूपी सर्वदाता सर्वगः सर्वकामदा भस्मोद्धूलि सर्वाङ्गो महापातकनाशनः भुक्तिप्रदो मुक्तिदाता जीवन्मुक्तो न संशयः एवं ध्यात्वा नचित्तो मध्वज्रकवचं पठेत् मामेव पश्यन् सर्वत्र समया सह सञ्चरेत् दिगम्बरं भस्मसुगन्धलेपनं चक्रं त्रिशूलं ढमरुं गदायुधं पद्मासनं योगी मुनीन्द्रवन्दितं दत्तेति नामस्मरणनित्यं दत्तेति नामस्मरणेन नित्यं पञ्चोपचारपूजा ॐ लं पृथिवीतत्त्वात्मने श्रीदत्तात्रेयाय नमः गन्धं परिकल्पयामि ॐ हं आकाशतत्त्वात्मने श्रीदत्तात्रेयाय नमः पुष्पं परिकल्पयामि ॐ यं वायुतत्त्वात्मने श्रीदत्तात्रेयाय नमः रूपं धूपं परिकल्पयामि ॐ रं वह्नितत्त्वात्मने श्रीदत्तात्रेयाय नमः दीपं परिकल्पयामि ॐ वं अमृततत्त्वात्मने श्रीदत्तात्रेयाय नमः अमृतनैवेद्यं परिकल्पयामि ॐ सं सर्वतत्त्वात्मने श्रीदत्तात्रेयाय नमः सर्वोपचारान् परिकल्पयामि ॐ द्राम् इति अष्टोत्तरशतवारं जपेत् अथ वज्रकवचं दत्तात्रेयस्य पातु सहस्राब्जेषु संस्थितः भालं पात्वा नसूयश्चन्द्रमण्डलमध्यगा कूर्चं मनोमय पातुहुं क्षं द्विदलपद्मभू ज्योतिरूपोक्षिणी पातु पातु शब्दात्मकः श्रुति नासिकां पातु गन्धात्मा मुखं पातु रसात्मका जिह्वां वेदात्मकः पातु दन्तोष्टवौ पातु धार्मिकः कपोलवत्त्रिभू पातु पात्वशेषममात्मवेत् स्वरात्मा षोडशाराब्जस्थितः स्वात्मावताद्गलं स्कन्दौ चन्द्रानुजा पातु भुजौ पातु कृतादिभू जतृणी शत्रुजित् पातु पातु वक्षस्थलं हरिः कादिठान्तद्वादशारपद्मगो मरुदात्मकः योगीश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरि पार्श्ववर्ती पातु पार्श्वस्थितः स्मृतः हठयोगादियोगाग्नः कुक्षिं पाति कृपानिधि डकारादिपकारान्ता दशारसरासीरुहे नाभिस्थले वर्धमानो नाभिं वह्नात्मकोऽवतु वह्नितत्त्वमयो योगी रक्षतान्मणिपूरकं कटिं कटिस्थब्रह्माण्डवासुदेवात्मकोऽवतु
वकारादिलकारान्ता षट्पत्राम्बुजबोधका जलतत्त्वमयो योगी स्वाधिष्ठानं ममावतु सिद्धासनसमासीन ऊरु सिद्धेश्वरोऽवतु वादिशान्तचतुष्प्रत्रसरोरुहनिबोधकः मूलाधारं महीरूपो रक्षताद्वीर्यनिग्रही पृष्ठं च सर्वतः पातु जानुन्यस्तकराम्बुजः जङ्घे पात्ववधूतेन्द्रः पात्वङ्घ्रितीर्थपावना सर्वाङ्गं पातु सर्वात्मा रोमाण्यवतु केशवा चर्माम्बरः पातु रक्तं भक्तप्रियोऽवतु मांसं मांसकरः पातु मज्जात्मकोऽवतु अस्तिनी स्थिरदिः पायान्मेधां वेधा प्रपालयेत् शुक्रं सुखकर पातु चित्तं पातु दृढाकृतिः मनोबुद्धिमहङ्कारं ऋषिकेशात्मकोऽवतु कर्मेन्द्रियाणि पात्वीश पातु ज्ञानेन्द्रियाण्यग्जः बन्धून् बन्धुत्तमः पायच्छत्रुभ्यः पातु शत्रुजित् गृहारामधनक्षेत्रपुत्रादीन् शङ्करोऽवतु भार्यां प्रकृतिवेत् पातु पश्वादीन् पातु सारग्नभृत् प्राणान् पातु प्रधानग्नो भक्ष्यादीन् पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरो मम प्राच्यां विषहरः पातु पात्वाग्नेयां मखात्मकः यां यां धर्मात्मकः पातु नैऋत्यां सर्ववैरिहृत् वराह पातु वारुण्यां वायव्यं प्राणदोऽवतु कौबेर्यं धनदः पातु पात्वेशान्यं महागुरु ऊर्ध्वं पातु महासिद्धः पात्वदस्ताज्जटाधरः रक्षाहीनं तु यत् स्थानं रक्षत्वादिमुनीश्वराः करन्यासा ॐ द्रां अङ्गुष्ठाभ्यां नमः ॐ द्रीं तर्जनीभ्यां नमः ॐ द्रूं मध्यमाभ्यां नमः ॐ द्रैं अनामिकाभ्यां नमः ॐ द्रौं कनिष्ठिकाभ्यां नमः ॐ द्रः करतलकरपृष्ठाभ्यां नमः हृदयादिन्यासः ॐ द्रां हृदयाय नमः ॐ द्रीं शिरसे स्वाहा ॐ द्रूं शिखायै वसट् ॐ द्रैं कवचाय हुम् ॐ द्रौं
नेत्रत्रयाय वौषट्। ॐ द्रः अस्त्राय फट्। ॐ भूर्भुवः सुवरोमिति दिग्विमोकः। अतः फलश्रुतिः एतन्मे वज्रकवचं यः पठेच्छृणुयादपि वज्रकायश्चिरञ्जीवी दत्तात्रेयोऽहमब्रुवम्। त्यागी भोगी महायोगी सुखदुःखविवर्जितः सर्वत्र सिद्धसङ्कल्पो जीवन्मुक्तोऽद्यवर्तते। इत्युक्त्वां दर्दधे योगी दत्तात्रेयो दिगम्बरा। दलादनोऽपि तज्जप्त्वा जीवन्मुक्तसवर्तते। बिल्लो दूरश्रवनाम तदानीं श्रुतवानिदं। सकृच्छ्रवणमात्रेण वज्राङ्गो भवदप्यसौ। इत्येतद्वज्रकवचं दत्तात्रेयस्य योगिनः। श्रुत्वा शेषं शम्भुमुखात् पुनरप्याह पार्वती। श्रीपार्वत्युवाच एतत्कवचमाहात्म्यं वद विस्तरतो मम। कुत्र केन कदा जाप्यं किं यज्जाप्यं कथं कथम्। उवाच शम्भुस्तत्सर्वं पार्वत्या विनयोदितं। श्रीपरमेश्वर उवाच शृणु पार्वती वक्ष्यामि समाहितमनाविलं। धर्मार्थकाममोक्षाणामिदमेव परायणम्। हस्त्यस्वरथपादाति सर्वैश्वर्यप्रदायकम्। पुत्रमित्रकलत्रादि सर्वसन्तोषसाधनम्। वेदशास्त्रादिविद्यानां निधानं परमं हि तत्। सङ्गीतशास्त्रसाहित्य सत्कवित्वविधायकम्। बुद्धिविद्या स्मृतिप्रज्ञा मतिप्रौढिप्रदायकम्। सर्वसन्तोषकरणं सर्वदुःखनिवारणं। शत्रुसंहारकं शीघ्रं यशः कीर्तिविवर्धनम्। अष्टसङ्ख्यमहारोगाः सन्निपातास्त्रयोदश। सन्नवत्यक्षिरोगाश्च विंशतिर्मेहरोगका। अष्टादश तु कुष्ठानि गुल्मान्यष्टविधान्यपि। अशीतिर्वातरोगाश्च चत्वारिंशत्तु पैत्तिका। 20 श्लेष्मरोगाश्च क्षयचातुर्धिकादयाः। मन्त्रयन्त्रकुयोगाद्याः कल्पतन्त्रादिनिर्मिता। ब्रह्मराक्षसवेतलकुष्माण्डादिग्रहोद्भवा। सङ्गजादेशकालस्तास्तपत्रयसमुत्थिता। नवग्रहसमुद्भूता महापातकसम्भवा। सर्वे रोगा प्रणश्यन्ति
सहस्रावर्तनाद्ध्रुवम् आयुतावृत्तिमात्रेण वन्ध्या पुत्रवती भवेत् अयुतद्वितया वृत्त्या यपमृत्युजयो भवेत् आयुतत्रितयाच्छैव खेचरत्वं प्रजायते सहस्रायुतदर्वाक् सर्वकार्याणि साधयेत् लक्ष्यावृत्त्या कार्यसिद्धिर्भवत्येव न संशयः विषवृक्षस्य मूलेषु तिष्ठन् वै दक्षिणामुखा कुरुते मासमात्रेण वैरिणं विकलेन्द्रियम् औदुम्बरतरोर्मूले वृद्धिकामेण जाप्यते श्रीवृक्षमूले श्रीकामी तिन्त्रिणी शान्तिकर्मणि ओजस्कामोऽश्वत्थमूले स्त्रीकामः सहकारके ज्ञानार्धी तुलसीमूले गर्भगेः सुतार्तिभिः धनार्धिभिस्तु सुक्षेत्रे पशुकामैस्तु गोष्ठके देवालये सर्वकामैस्तत्काले सर्वदर्शितं नाभिमात्रजले स्थित्वा भानुमालोक्य यो जपेत् युद्धे वा शास्त्रवादे वा सहस्रेण जये भवेत् कण्ठमात्रे जले स्थित्वा यो रात्रौ कवचं पठेत् ज्वरापस्मारकुष्ठादि तापज्वरनिवारणं यत्र यत् स्यात् स्थिरं यद्यत् प्रसन्नं तन्निवर्तते तेन तत्र हि जप्तव्यं ततः सिद्धिर्भवेद्ध्रुवम् इत्युक्तवान् शिवो गौर्यै रहस्यं परमं शुभं यः पठेत् वज्रकवचं दत्तात्रेयसमो भवेत् एवं शिवेण कथितं हिमवत्सुतायै प्रोक्तं दलादमुनये त्रिसूतेन पूर्वं यः कोऽपि वज्रकवचं पठतीह लोके दत्तोपमश्चरति योगिवरश्चिरायुः इति श्रीरुद्रयामले हिमवत्खण्डे उमामहेश्वरं वादे श्रीदत्तात्रेयवज्रकवचस्तोत्रम्।